दिनकरा शुभकरा दिव्य प्रभाव अनवद्य संचार आदित्य देवा। दिनकरा शुभकरा दिव्य प्रभाव अनवद्य संचार आदित्य देवा। ఉదయ కిరణాల శోభిత హేళి వందనంబుల సేతు అందుకో స్వామి। ఉషోదయ కిరణాల శోభిత హేళి వందనంబుల సేతు అందుకో స్వామి। సప్తాశ్వరథమున చరించువాడ సప్తాశ్వరథమున చరించువాడ దీప్తితో లోకాల దీవించు ప్రభువా దీప్తితో లోకాల దీవించు ప్రభువా। దినకరా శుభకరా దివ్య ప్రభావ अनवद्य संचार आदित्य देवा। दिनकरा शुभकरा दिव्य प्रभाव अनवद्य संचार आदित्य देवा। ప్రవిమల దృక్కుల భవ్య ప్రకాశ సవినయంబుగ నీదు సంస్తుతి చేతు। ప్రవిమల దృక్కుల భవ్య ప్రకాశ సవినయంబుగ నీదు సంస్తుతి చేతు। ఉదయ ప్రభాకర సదమల హృదయ మధ్యాహ్న మార్తాండ మాణిక్య తేజ। ఉదయ ప్రభాకర సదమల హృదయ మధ్యాహ్న మార్తాండ మాణిక్య తేజ। సాయంత్ర భానుడ శైత్య కిరణుండ తోయంబులిడుదును హాయిగా నీకు। సాయంత్ర భానుడ శైత్య కిరణుండ తోయంబులిడుదును హాయిగా నీకు। దినకరా శుభకరా దివ్య ప్రభావ अनवद्य संचार आदित्य देवा। दिनकरा शुभकरा दिव्य प्रभाव अनवद्य संचार आदित्य देवा। अनवद्य संचार आदित्य देवा। अनवद्य संचार आदित्य देवा। श्रीयमाष्टकम्। सावित्र्युवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरा। धर्मं सूर्यसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहम्। येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पाप
पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्रह्मणोऽम्बेशेन ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परं ब्रह्मतमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्तं शक्तिभजनं कर्मपाकमुवाच ॐ श्री आदित्यद्वादशनामस्तोत्रम् आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्ति द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च इति श्री आदित्य द्वादशनामस्तोत्रम् ॐ श्री सूर्यपञ्जरस्तोत्रम् उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवननेत्रं नूत्नरत्नोपमेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्द्यं सुन्दरं विश्वमूर्तिम् ॐ शिखायां भास्कराय नमः ललाटे सूर्याय नमः भ्रूमध्ये भानवे नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः नेत्रयोः सवित्रे नमः मुखे भास्कराय नमः ओष्ठयोः पर्जन्याय नमः पादयोः प्रभाकराय नमः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः ॐ हंसां हंसीं हंसूं हंसैं हंसौं हंसः ॐ सत्यतेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा ॐ
स्थितिरूपककारणाय पूर्वादिग्भागे मां रक्षतु। ॐ विष्णुतेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा। ॐ प्रचण्डमार्ताण्डवुग्रतेजोरूपिणे मुकुरवर्णाय तेजोवर्णाय मम। सर्वराजस्त्रे पुरुषवशीकरणार्थं पश्चिमदिग्भागे मां रक्षतु। ॐ रुद्रतेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा। ॐ भवाय रुद्ररूपिणे उत्तरदिग्भागे सर्वमृत्योपशमनार्थं मां रक्षतु। ॐ अग्नितेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा। ॐ तिमिरतेजसे सर्वरोगनिवारणाय ऊर्ध्वदिग्भागे मां रक्षतु। ॐ सर्वतेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा। ॐ नमस्कारप्रियाय श्रीसूर्यनारायणाय अधो दिग्भागे सर्वाभीष्टसिद्ध्यर्थं मां रक्षतु। मार्ताण्डाय नमः, भानवे नमः, हंसाय नमः, सूर्याय नमः, दिवाकराय नमः, तपनाय नमः, भास्कराय नमः, मां रक्षतु। मित्र रवि सूर्य भानु खगपोष हिरण्यगर्भ मरीच्यादित्य सवित्कर्क भास्करेभ्यो नमः। शिरस्थाने मां रक्षतु। सूर्यादिनवग्रहेभ्यो नमः। ललाटस्थाने मां रक्षतु। धराय नमः, ध्रुवाय नमः, सोमाय नमः, अथर्वाय नमः, अनिलाय नमः, अनलाय नमः, प्रत्यूषाय नमः, प्रतापाय नमः। मूर्ध्निस्थाने मां रक्षतु। वीरभद्राय नमः, गिरीशाय नमः, शम्भवे नमः, अजैकपदे नमः, अहिर्बुध्ने नमः, पिनाकिने नमः, भुवनाधीश्वराय नमः, दिशान्तपतये नमः, पशुपतये नमः, स्थाणवे नमः, भवाय नमः। ललाटस्थाने मां रक्षतु। धात्रे नमः, अंशुमते नमः, पूष्णे नमः, पर्जन्याय नमः, विष्णवे नमः। नेत्रस्थाने मां रक्षतु। अरुणाय नमः, सूर्याय नमः, इन्द्राय नमः, रवये नमः, सुवर्णरेतसे नमः, यमाय नमः, दिवाकराय नमः। कर्णस्थाने मां रक्षतु। असिताङ्गभैरवाय नमः, रुरुभैरवाय नमः, चण्डभैरवाय नमः, क्रोधभैरवाय नमः, उन्मत्तभैरवाय नमः, भीषणभैरवाय नमः, कालभैरवाय नमः, संहारभैरवाय नमः। मुखस्थाने मां रक्षतु। ब्राह्म्यै नमः, महेश्वर्यै नमः, कौमार्यै नमः, वैष्णव्यै नमः, वाराह्यै नमः, इन्द्राण्यै नमः, चामुण्डायै नमः। कण्ठस्थाने मां रक्षतु। इन्द्राय
अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः बाहुस्थाने मां रक्षतु मेषादिद्वादश राशिभ्यो नमः हृदयस्थाने मां रक्षतु खड्गायुधाय नमः पाशायुधाय नमः अंकुशायुधाय नमः गदायुधाय नमः त्रिशूलायुधाय नमः पद्मायुधाय नमः चक्रायुधाय नमः कटिस्थाने मां रक्षतु मित्राय नमः दक्षिणहस्ते मां रक्षतु रवये नमः वामहस्ते मां रक्षतु सूर्याय नमः हृदये मां रक्षतु भानवे नमः मूर्ध्निस्थाने मां रक्षतु खगाय नमः दक्षिणपादे मां रक्षतु पूष्णे नमः वामपादे मां रक्षतु हिरण्यगर्भाय नमः नाभिस्थाने मां रक्षतु मरीचये नमः कण्ठस्थाने मां रक्षतु आदित्याय नमः दक्षिणचक्षुषि मां रक्षतु सावित्रे नमः वामचक्षुषि मां रक्षतु भास्कराय नमः हस्ते मां रक्षतु अर्काय नमः कवचे मां रक्षतु ॐ भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् इति श्रीसूर्यपञ्जरस्तोत्रम् ॐ श्रीमहाकालशनिमृत्युञ्जयस्तोत्रम् नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गे त्रिदण्डी शरचापहस्तः शम्भुर्महाकालशनिः पुरारिज्जयत्य शेषासुरनाशकारी मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितं पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनिर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणमपमृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यत्स्थवं शुभं प्रतिनाम चतुर्थ्यन्तं नमोऽन्तं मनुनायुतं श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवाधुना सर्वमङ्गलमाङ्गल्यं
सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरणमायुर्वृद्धिकरं नृणाम् यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुष्व महेश्वरी। अस्य श्रीमहाकालशनिमृत्युञ्जयस्तोत्रमन्त्रस्य पिप्पलादऋषिरनुष्टुप् छन्दो महाकालशनिर्देवता बीजमायसी शक्तिः कालपुरुषायेति कीलकं मम कालापमृत्युनिवारणार्थे पाठे विनियोगः। ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्निविन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेन्मन्दं बाहुर्महाग्रहं न्यसेत् हृदि न्यसेन्महाकालं गुह्ये कृशतनुं न्यसेत् जान्वोस्तोडुचरं न्यस्य पादयोस्तु शनैश्चरम् एवं न्यासविधिं कृत्वा पश्चात्कालात्मनः शनेः न्यासं ध्यानं प्रवक्ष्यामि तनो ध्यात्वा पठेन्नरः कल्पादियुगभेदांश्च करङ्गन्यासरूपिणः कालात्मनो न्यसेत् गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रभवाद्यब्दान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः सौरये च नमस्तेस्तु गण्डयोर्विन्यसेतृतून् श्रावणं भावये दक्ष्णोर्नमः कृष्णनिभाय च महोग्राथ नमो भाद्रं तथा श्रवणयोर्न्यसेत् नमो वैदुर्निरीक्ष्याय चास्विनं विन्यसेन्मुखे नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षं न्यसेत् बाह्वोर्महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वैचोदरे न्यसेत् मन्दगाय नमो मेढ्रे न्यसेद्वै फाल्गुनं तथा ऊर्वोन्यसेत् चैत्रमासं नमः शिवोद्भवाय च वैशाखं विन्यसेत् जान्वोर्नमः संवर्तकाय च जङ्घयोर्भावये ज्येष्ठं भैरवाय नमस्तथा आषाढं पादयोश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः पादमस्तके न्यसेदाशीर्षपादां ते शुक्लपक्षं ग्रहाय च न्यसेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेत् न्यसेत् कुल्भद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावयेच्छम्भो भये शिष्टतमाय ते जानुद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः ऊरुद्वये वारुणक्षं न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेढ्रे जटाजूटधराय च पृष्ठ
उत्तरभाद्रं च कराळाय नमस्तथा रेवतीं च न्यसेन्नाभौ नमो मन्दचराय च गर्भदेशे न्यसेतस्रं नमः श्यामतराय च नमो भोगीस्रजे नित्यं यमं स्तनयुगे न्यसेत् न्यसेत्कृत्तिकां हृदये नमस्तैलप्रियाय च रोहिणीं भावयेत्थस्ते नमस्ते खड्गधारिणे मृगं न्यसेद्वामहस्ते त्रिदण्डोल्लसिताय च दक्षोद्वे भावयेद् रौद्रं नमो वै बाणधारिणे पुनर्वसुमोद्भवामे नमो वै चापधारिणे तिष्यं न्यसेद्दक्षबाहौ नमस्ते हरमन्यवे सार्पं न्यसेद्वामबाहौ चोग्रचापाय ते नमः माघां विभावयेत्कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगश्यं च नमः क्रूरग्रहाय च भावयेत्दक्षनासायामर्यमाणश्च योगिने भावयेद्वामनासाया हस्तक्षं धारिणे नमः त्वाष्ट्रं न्यसेद्धक्षकर्णे कृसरान्नप्रियाय ते स्वातिं न्यसेद्वामकर्णे नमो ब्रह्ममयाय ते मैत्रं न्यसेद्वामनेत्रे नमोऽन्धलोचनाय ते शाक्रं न्यसेच्च शिरसि नमः संवर्तकाय च विष्कम्भं भावयेच्छीर्ष सन्धौ कालाय ते नमः प्रीतियोगं ध्रुवौ सन्धौ महामन्द नमोऽस्तु ते नेत्रयोः सन्धावायुष्मद्योगं भीष्माय ते नमः सौभाग्यं भावयेन्नासा सन्धौ फलासनाय च शोभनं भावयेत्कर्णे सन्धौ पुण्यात्मने नमः नमः कृष्णायातिगण्डं हनुसन्धौ विभावयेत् नमो निर्मांसदेहाय सुकर्माणं शिरोधरे धृतिं न्यसेद्दक्षबाहौ पृष्ठे छायासुताय च तन्मूलसन्धौ शूलं च न्यसेदुग्राय ते नमः तत्कूर्परे न्यसेद्गण्डे नित्यानन्दाय ते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तदङ्गुलीमूलसन्धौ कृष्णाय ते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः तत्कूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाज्ञये नमः व्यतिपातं कराग्रेषु न्यसेत्कालकृते नमः वरीयांसं दक्षपार्श्वसन्धौ कालात्मने नमः परिघं भावयेद्वामपार्श्वसन्धौ नमोऽस्तु ते न्यसेद्धक्षोरुसन्धौ च शिवं वैकालसाक्षिणे तज्जानौ भावयेत्सिद्धिं महादेहाय ते नमः साध्यं न्यसेच्च तत्कुल्फ सन्धौ घोराय ते नमः न्यसेत्तदङ्गुलीसन्धौ शुभं रौद्राय ते नमः न्यसेद्वामोरुसन्धौ च शुक्लं कालविदे नमः ब्रह्मयोगं च तज्जानौ न्यसेत्सत्योगिने नमः
ऐन्द्रं तत्कुल्फसन्धौ च योगाधीशाय ते नमः न्यसेत्तदङ्गुलीसन्धौ नमो भव्याय वैधृतिं चर्मणि भवकरणं भावयेत्यज्वने नमः बालवं भावयेत्रक्ते संहारक नमोऽस्तु ते कौलवं भावयेदस्त्री नमस्ते सर्वभक्षिणे तैतिलं भावयेन्मांसे आममांसप्रियायते गरं न्यसेत्यपायां च सर्वग्रासाय ते नमः न्यसेद्वणिजं मज्जायां सर्वान्तक नमोऽस्तु ते वीर्ये विभावयेद्विष्टिं नमो मन्युग्रतेजसे रुद्रमित्रपितृवसु वारिण्येतांश्च पञ्च च मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः खगेशाय च खस्ताय खेचराय स्वरूपिणे पुरुहूतशतमखे विश्ववेधो विधुंस्तथा मुहूर्तांश्च वामपाद नखेषु भावयेन्नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते वह्निनक्तं चरांश्चैव वरुणार्यमयोनिकान् मुहूर्तांश्च दक्षहस्तनखेषु भावयेन्नमः लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते गिरिशाहिर्बुध्नपूषा जपादंस्रांश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते यमाग्निचन्द्रादिति कविधातॄंश्च विभावयेत् ऊर्ध्वहस्तदक्षनखेष्वन्त्यकालाय ते नमः तुलोच्चस्थाय सौम्याय नक्रकुम्भगृहाय च समीरत्वष्ट्रुजीवांश्च विष्णुतिग्मत्युतीन्यसेत् ऊर्ध्ववामहस्तनखेष्वन्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेद्भीमतृसे नमः सोमवारं न्यसेदास्ये नमो मृतप्रियाय च भौमवारं न्यसेत्स्वान्ते नमो ब्रह्मस्वरूपिणे मेढ्रे न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते घटिकां न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन् नमस्तेस्तु सर्वपापप्रणाशक त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालनुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्प
भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसारं भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेवं जगत्सर्वं काल एव विलीयते कालरूपः स्वयं शम्भुः कालात्मा ग्रहदेवता चण्डीशो रुद्रडाकिन्या क्रान्तश्चण्डीश उच्यते विद्युदाकलितो नद्या समारूढो रसाधिपः चण्डीशः सुखसंयुक्तो जिह्वया ललितः पुनः क्षतजस्तामसी शोभे स्थिरात्मा विद्युतायुतः नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठेत् शृणुयाद्वापि ध्वात्या सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये ज्वराः सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकाः दिवासौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत् जन्मक्षे च यदा सौरे जपेदेतत्सहस्रकं वेधगे वामवेधे वा जपेदर्थसहस्रकं द्वितीये द्वादशे मन्दे तनौ वाचाष्टमेऽपि वा तत्तद्रासो भवेत् यावत् पठेत् तावत् दिनावधि चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयं वाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकालालये पीठे यथवा जलसन्निधौ पुण्यक्षेत्रे स्वत्थमूले
तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमः समन्वितं प्रातःकाले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलात् वायोर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्यो भयं भवेत् आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं शनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनेयं महादेवी नैवा भक्तस्य कस्यचित् इति मार्तण्डभैरवतन्त्रे महाकालशनिमृत्युञ्जयस्तोत्रम्। श्रीसूर्यनारायणा वेदपारायणा लोकरक्षामणि दैवचूडामणि आत्मरक्षा नमः पापशिक्षा नमो विश्वकर्ता नमो विश्वभर्ता नमो देवता चक्रवर्ती परब्रह्ममूर्ति त्रिलोकैकनाथाधिनाथ महाभूत प्रेतंबुलुन्नीवयै ब्रोवुमेल्लप्पुडुन् भास्करा हस्करा पद्मिनी वल्लभा वल्लकी गानलोला त्रिमूर्ति स्वरूपा विरूपाक्ष नेत्र महादेव्यगात्रा चिन्त्यावतारा निराकार धीरा पराकय्यवोयय्य दुर्दान्तनिद्धूत तापत्रयाभीलदावाग्निरुद्रा तनुद्भूत निस्सार गम्भीर सम्भावितानेक कामाद्यनीकम्बुलन्दाके एकाकिनै चिक्के दिक्कुनुन्गाननालेकयुन्नाड नीवाडनो तन्रे जेगेयमाना कटाक्षम्बुनन्नन् कृपादृष्टिवीक्षिंचि रक्षिंचु वेगन् मुनीन्द्रादिवन्द्या जगन्नेत्रमूर्ति प्रचण्ड स्वरूपुण्डवैयुण्डि चण्डांशु सारथ्यमन्गुण्टि नाकुण्टि यस्वम्बुलेडिट्टि चक्रम्बुलुन्दाल्चि त्रोलङ्गमात्ताण्डरूपुण्डवै चण्डव राक्षसाधीशुलन् काञ्चि कर्मानुसाराग्रदोषम्बुलन्द्रुञ्चि कीर्ति प्रतापम्बुलन् मिञ्चि नीदासुलन् गाञ्चि इष्टार्थमुल्कूर्तुवो दृष्टिवेल्पा महापापकर्मालकुन्नालयम्बैनयी देहभारं बभारं भुगानीक शूरोत्तमावुप्पुलन् तप्पुलन् मीरमुल्मानि पालिम्पवे सहस्रां सुण्डवैनट्टि नी कीर्ति कीर्तिंपनेनेत्तुना द्वादशात्मा दयाळुत्वमुन् तत्त्वमुन् जोपिनात्मभेदम्बुलन् पापि पोषिंप नीवन्तु निन्नुन् प्रशंसिंपनावन्तु आशेषभाषाधिपुल्गानगालेरुनी दिव्यरूप ప్రభావంబు కానంగనేనంత ఎల్లప్పుడున్ స్వల్ప జీవుండనౌదున్ మహాకష్టుడన్నిష్టయున్ లేదు నీ పద్మపాదంబులే సాక్షి దుశ్చింతలన్ బాపి నిశ్చింతుగం చేయవే కామితార్థప్రదా శ్రీ మహాదైవరాయ పరావస్తులైనట్టి మూడక్షరాలన్ స్వరూపంబు నీ దండకం బిమ్మహిం